नमामि शङ्करं साक्षाद्यदाधारमिदं जगत्। कालरूपं यथा कालं बोध्यामास तं शिवम्। कालेन फलमूलानि जायते अन्नादिकानि च। शीतोष्णसंभावश्च सदा कालेन जायते। सूर्यस्तपति कालेन ज्योतिषाङ्गण एव च। कालेन जायते वृष्टिर्नावृष्टिस्तथा विभो। कालेन मृज्यते सृष्टि ब्रह्मणा वै पुनः पुनः। कालन पालनं तत्र कुरुने विष्णुरव्या। कालेन स्वेच्छया शम्भुः संहारं प्रकरोति च। यत्किचिदिह तत्सर्वं कालाधीनं न संशय। स एव कालो भगवानीश्वरो ब्रह्मसंज्ञितः। शिव साक्षाच्च वेदेषु कथ्यते वेदवादिभिः।